रुद्रोऽहम्। अथ जगद्गुरु स्वरसहित परिष्कर्ता चतुर्वेद ज्ञान ब्रह्मा सिद्धगुरु श्री रमणानंद महर्षि पठिता शुक्ल यजुर्वेदीया एकरुद्रवाराभिषेचनं करिष्ये। गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम्। नमस्ते रुद्रमन्यवभूतोत इषवे नमः बाहुभ्यामुदते नमः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकसीः। यामिषुं गिरिसन्तहस्ते बिभर्ष्यस्तवे शिवां गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिगुंश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यो धराजीः परासुव। असौ यस्ताम्रो अरुणा उत बभ्रुः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुं हेडयीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः स दृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे आतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जां याश्च ते हस्त इषवः पराता भगवो वप। विज्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्य या इषव आभुरस्य निषङ्गदिः। याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विस्पतस्त्वम यक्ष्मया परिभुजा। ॐ नमो भगवते रुद्राय। परिते धन्वनो हेतिरस्मान् पृणक्तु विश्वतः अथो या इषुधिस्तवारे अस्मन्निधेहितम्। अवतत्य धनुष्ट्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने।
मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोत मातरं मानः रियास्तन्वो रुद्ररीरिषः मानस्तोके तनये मान आयुषे मानो घोषु मानो अश्वेषु रीरिषः मानो वीरान् रुद्रभामिनो वधीर्हविष्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्येतिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमः नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिना आव्याधिनीनां पतये नमो नमो निषङ्गिने ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषङ्गिण इसुधिमते तस्कराणां पतये नमो नमः श्रुकायिभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तं चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः येषु मद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो यद्भ्यश्च वो नमः ॐ नमो भगवते रुद्राय नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृगुंहतीभ्यश्च वो नमः
नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः शत्रुभ्यः संगृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निषादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमः नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च श्रीपिविष्टाय च नमो मीढुष्टमाय चेसुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय चावस्वन्याय च नमो नादेयाय च वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नम उर्वर्याय च खल्याय च ॐ नमो भगवते रुद्राय नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नम आसुषेनाय चासुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिणे चेसुधिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च पैशन्ताय च
नमः कूप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेध्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च मूल्याय च नमः शस्याय च हीण्याय च नमः सिकच्याय च प्रवाह्याय च नमः किगुंसिलाय च शयनाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपच्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेश्याय च नमः काठ्याय च गह्वरेष्ठाय च ॐ नमो भगवते रुद्राय नमः शुष्क्याय च हरित्याय च नमः पागुं सौव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमः ईशुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रावे अन्धसस्पति दरिद्रनीललोहित आसां प्रजानामीशां पशूनां माभिर्मा रोङ्मोचनः किञ्चन ममत् इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा शमसद्विपदे चतुष्पदे विश्वम् पुष्टं ग्रामे अस्मिन्ननातुरम् याते रुद्रशिवा तनोः शिवा विस्वाहा भेषजि शिवा ऋतस्य भेषजि तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्पृणक्त् परित्वेषस्य दुन्मति रघायोः अवस्थिरा मघवद्यस्तनुष्व मीड्भस्तोकायतनयाय मृड मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि
विकिरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽयमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असंख्याता सहस्राणि ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यन्नवेन्तरिक्षे भवा अधि तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ॐ नमो भगवते रुद्राय नीलग्रीवाः शिथिकण्ठादिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शिथिकण्ठाः शर्वा अधः क्षमाचराः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ये वृक्षेषु शिस्पिञ्जर नीलग्रीवा विलोहिताः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ये पथाम्पतिरक्षय ऐलवृदा आयुर्युधः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रुकाहस्ता निषङ्गिणः तेषागुं सहस्रयोजनेव धन्वानि तन्मसि येनेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयोजनेव धन्वानि तन्मसि य एतावन्तश्च भूयागुं सश्च दिशो रुद्रा पितस्थिरे तेषागुं सहस्रयोजनेव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्ष्यमिषवः तेभ्यो 10 प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितमेष शां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वाद इषवः तेभ्यो 10 प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितमेषां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवः तेभ्यो 10 प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं भीष्मो यश्च नो द्वेष्टितमेषां जम्भे दद्मः
वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे दीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्तीनि च मे परुगुंसि च मे शरीराणि च मा आयुश्च मे जरा च मे यज्ञेन कल्पन्ताम् इति जगद्गुरु स्वरसहित परिष्कर्ता चतुर्वेद ज्ञान ब्रह्मा सिद्धगुरु श्री रमणानंद महर्षि पठिता शुक्ल यजुर्वेदीया एकरुद्रवाराभिषेचन मंत्र पठनम् संपूर्ण